ఐదవది దశకం విరాట్ పురుష ఉత్పత్తి మెట్టు సాంద్రానంద రాగం. వ్యక్తావ్యక్తమిదం న కించిదభవత్ ప్రాక్ ప్రాకృత ప్రక్షయే మాయాయాం గుణసామ్యరుద్ధ వికృతౌ త్వయ్యాగతాయాం లయం నో మృత్యుశ్చ తదామృతం చ సమభూత్ నాగ్నో న రాత్రే స్థితిః తత్రైకస్వమశిష్యత కిల పరానంద ప్రకాశాత్మనా కాలః కర్మ గుణాశ్చ జీవనివః విశ్వంచ కార్యం విభో చిల్లీలారతిమేయుషి త్వయి తదా నిర్లీనతామాయయుః తేషాం నైవ వదంత్యసద్వమయి భో శక్త్యాత్మనా తిష్టతాం नो चेत् किं गगन प्रसून सदृशां भूयो भवेत् संभवः एवञ्च द्विपरार्तकाल विगतौ ईक्षांसि सृक्षात्मिकां बिभ्राणे त्वयि सुक्षुभे त्रिभुवनि भावाय माया स्वयं मायातः खलु कालशक्तिरखिला दृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विततो तस्या सहायक्रियां माया सन्निहितो प्रविष्ट वपुषा साक्षीति गीतो भवान् वेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैव परः कालादि प्रतिबोधिता भवता संचोदिता च स्वयं माया सा खलु बुद्धितत्त्वमसृजत् योऽसौ महानुष्यते तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानः स्वयं जीवेऽस्मिन् खलु निर्विकल्पमहमिति उद्बोधनिष्पादकः चक्रेऽस्मिन् सविकल्पबोधकमहन् तत्त्वं महान् कल्वसौ सम्पुष्टं त्रिगुणैस्तमोति बहुलं विष्णो भवत्प्रेरणात् सोऽहं च त्रिगुणक्रमात् त्रिविधतामासात्य वैकारिको भूयस्तैजस तामसाविति भवन्नाद्येन सत्त्वात्मना ते वानिन्द्रियमानिनो कृतदिशा वातार्कभाष्यस्विनो वक्नीन्द्राच्युतमित्रकान् विदुविति श्रीरुद्रशारीरकान् भूमन्मानसबुद्ध्यहङ्कृतिमिलच्चित्ताख्यवृत्त्यन्विदं तच्चान्तःकरणं विभो तव बलात् सत्त्वांश एवासृजत् जातस्तैजसतो दशेन्द्रियगणतत्तामसांशात् पुनः तन्मात्रं नभसो मरुत्पुरपते शब्दो जनित्वद्बलात् शब्दात् व्योम ततः ससर्जित विभो स्पर्शं ततो मारुतं तस्मात् रूपमतो महोत च रसं तोयं च गन्तं महीम् एवं माधव पूर्वपूर्वकलनादाद्यात्य धर्मान्वितं बोधग्राममिमं त्वमेव भगवन् प्राकाशयस्तामसात् एते भूतगणास्ततेन्द्रियगणा देवाश्च जाता पृथक् नोषे गुर्भुवनाण्डनिर्मितिविधौ देवैरमीभिस्तदा त्वं नानाविधसूक्तिभिर्नुतगुणतत्त्वान् यमून्याविशन् चेष्टाशक्तिमुदीर्य तानि घटयन् हैरण्यमण्डं व्यदाः अण्डं तत्खलु पूर्वसृष्टसलिले तिष्ठत् सहस्रं समाः निर्बिन्दन्न कृताश्चतुर्दश जगद्रूपं विराडाह्वयं साहस्रैकरपादमूर्धनिवहैर्निःशेष जीवात्मको निर्भातोऽसि मरुत्पुराधिपसमां त्रायस्व सर्वमयात्. श्रीहरये नमः. सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द.